आयतनो आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति ओ चन्द्रमस आयतनो आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा पामायतनो आयतनवान् भवति यो नक्षत्रवान् भवति आपो वै नक्षत्राणामायतनो आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा आयतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनो आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनो आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद भक्तेव तिष्ठति विष्णो